छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत तां देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् अश्वांश्च पातयामास रथं सारथिना सह हताश्वस्य तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिकानिधनोद्यतः चिच्छेदापततस्तस्य मुद्गरन्निशितैश्चरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तञ्चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परम् चक्रतः प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पाट्य भ्रामयामास चिक्षेप धरणीतले।